इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। राष्ट्रियसुरक्षापरामर्शदः अजीत डोभालः उक्तवान् यत् भारतं स्वदेशीयप्रौद्योगिक्याः उपयोगेन ऑपरेशन सिन्दूर इत्यस्मिन् सफलतां प्राप्तुं समर्थम् अभवत्। सः छात्रान् आहूतवान् यत् ते कृत्रिमबुद्ध्या क्वाण्टम् तन्त्रज्ञानेन च 47-उत्तर-2000तमवर्षपर्यन्तं विकसितराष्ट्रं निर्माणं कुर्युः। सर्वकारेण देशस्य स्वच्छ स्थायी वस्तुवाहन गतिशीलतायाः परिवर्तनस्य सहायतार्थं विद्युत् वाहनानां प्रोत्साहनार्थं योजना समारब्धा। अन्ताराष्ट्रिय मुद्राकोषेण UPI इति मुद्राविनिमय प्रणाल्याः प्रशंसा कृता। उक्तञ्च अनया प्रणाल्या एव भारतं द्रुततर मुद्राविनिमये विश्वनायकः अभवत्। टेस्ट क्रिकेट क्रीडायाम् इंग्लैंड दलेन 7 क्रीडकानां हानौ 53,300 धावनाङ्काः समार्जिताः। अथ वार्ताः विस्तरेण। राष्ट्रियसुरक्षापरामर्शदः अजीत डोभालः उक्तवान् यत् भारतं स्वदेशीयप्रौद्योगिक्याः उपयोगेन ऑपरेशन सिन्दूर इत्यस्मिन् सफलतां प्राप्तुं समर्थम् अभवत्। तस्मात् 28 निमेषेषु एव पाकिस्तानपारं 9 वा 10 लक्ष्याणां प्रहारोऽपि साधितः। अद्य IIT मद्रास इत्यस्य 62तमे दीक्षान्तसमारोहे स्वभाषणे सः अवदत् यत् ऑपरेशन सिन्दूरस्य समये भारतीयसैन्यस्य पार्श्वे युद्धक्षेत्रे ब्रह्मोस एकीकृत वायुनिर्देशनप्रणाली रडार इत्याद्यः अत्याधुनिक देशीय प्रौद्योगिक्यः आसन्। This is the spirit that I want each one of you to go. Will you have that passion for your nation? Is it something that you realize it is too late, or you realize in 2025 that you have to take the country in 2047? Make it a proud country, a major power in military terms, in economic terms, in science and technology, and everything and every area of the human activity. If you can manage your time, you can manage your energy, and you can manage your mind and spirit, you can achieve it. श्रीडोभालः अवदत् यत् एषः सहस्रवर्षेषु एकः सुसमयः वर्तते यद्धि देशस्य युवानः एतत् त्यक्तुं न शक्नुवन्ति। सः छात्रान् युवान् च आह्वानं कृतवान् यत् ते दुर्लभपृथिवीखनिजाः, कृत्रिमबुद्धिः, क्वाण्टम् कम्प्यूटिंग् च इत्यादीनां संसाधनानाम् उपयोगेन प्रौद्योगिकीनाम् आविष्कारं कृत्वा 47-उत्तर-2000तमवर्षपर्यन्तं देशं विकसितराष्ट्रं प्रति उन्नयेयुः। सः प्रतिपादितवान् यत् शिक्षा कौशल प्रौद्योगिक्या युक्तं विशालयुवजनसङ्ख्याकं भारतम् अग्रिमेषु वर्षेषु देशस्य सर्वाङ्गिकवृद्धौ योगदानं कर्तुं शक्नोति। बृहदुद्यममन्त्री HD कुमारस्वामी अद्य PM E-ड्रैव् योजनायाः अन्तर्गतं E-ट्रक् इति विद्युच्चालित ट्रक् यानानां प्रोत्साहनार्थं योजनां प्रारब्धवान्। सर्वकारेण देशस्य स्वच्छस्थायी वस्तुवाहन गतिशीलतायाः परिवर्तने सहायतार्थं विद्युत्वाहनानां समर्थनं प्रथमवारम् आरब्धं वर्तते। अस्मिन् अवसरे वदन् श्री HD कुमारस्वामी प्रोक्तवान् यत् दिल्लीनगरे पञ्जीकृतानां प्रायः 100 E-ट्रक् यानानां कृते प्रोत्साहनं दातुं समर्पितं प्रावधानं कृतम् अस्ति, यत्र 100 कोटिरूप्यकाणां व्ययः भवेत्। IMF इति अन्ताराष्ट्रिय मुद्राकोषेण यूनिफाइड पेमेंट्स इंटरफेस सिस्टम UPI इत्यस्य मुद्राविनिमय प्रणाल्याः प्रशंसा कृता। उक्तञ्च अनया प्रणाल्या एव भारतं द्रुततर मुद्राविनिमये विश्वनायकः अभवत्। ग्रोइंग रिटेल डिजिटल पेमेंट्स इति शीर्षकोपेते अस्मिन् लेखे उक्तं यत् UPI इत्यनेन भारते डिजिटल मुद्राविनिमय परिदृश्यं परिवर्तितं वर्तते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र
अथ न्यूस् ऑन AIR मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी श्वः वीडियो कॉन्फरेंस इति दृश्यसम्मेलनद्वारा विभिन्नेषु सर्वकारीयेषु विभागेषु संस्थासु च नवनियुक्तानां युवानां कृते 51,000 नियुक्तिपत्राणां वितरणं करिष्यति। सः अस्मिन् अवसरे नवनियुक्तान् युवजनान् अपि सम्बोधयिष्यति। 16तम उद्योगसम्मेलनं देशे 47 स्थानेषु भविष्यति। केन्द्रसर्वकारस्य मन्त्रालयेषु विभिन्नविभागेषु च एताः नियुक्तयः भवन्ति। श्रावणमासस्य कावडयात्रा अद्य समारब्धा। प्रातःकालादारभ्य बहुसंख्याकाः तीर्थयात्रिकाः गंगाजलं समानेतुम् उत्तराखण्डस्य हरिद्वारं, ऋषिकेशं, नीलकण्ठमहादेवं, गंगोत्रीधाम च प्रविशन्तः सन्ति। कावडयात्रायाम् अभिलक्ष्य सर्वकारेण प्रशासनेन च यात्रायाः सर्वाः पूर्वसिद्धताः कृताः सन्ति। अद्य इलेक्ट्रॉनिक्स तथा सूचना प्रौद्योगिकी मन्त्रालयः नवदिल्लीनगरे ट्रांसिशनिंग टू क्वांटम साइबर रेडिनेस इत्यनेन शीर्षकेण श्वेतपत्रं समारब्धम्। श्वेतपत्रमिदं विभिन्नक्षेत्राणां संस्थानां कृते स्वस्य क्वांटम सुरक्षित प्रवासमारब्धुं क्वांटम सज्जतायै च बहुमूल्यं मार्गदर्शकं करोति। जम्मूकश्मीरे राज्य अन्वेषण संभागेन आतंकवाद वित्तपोषण अन्वेषणस्य भागरूपेण जम्मू, डोडा, हंडवाड़ा इत्यादिषु 3 स्थानेषु अन्वेषणाभियानं कृतम्। क्रिप्टोमुद्रायाः माध्यमेन सीमापारं वित्तपोषणं कृत्वा आतंकवादस्य प्रेरणायाः अथ शान्तेः अस्थिरता प्रयत्नानां च षड्यन्त्रं लक्ष्यीकृत्य अन्वेषणमिदं कृतं वर्तते। ह्यः एकस्मिन् दिने एव 5,000 शरणार्थीपरिवाराः स्वदेशम् अफगानिस्तानं प्रति प्रत्यागतवन्तः। प्रत्यागतेषु अधिकांशाः परिवाराः ईरान देशे निवसन्तः आसन्। शरणार्थीनां विशालपरिमाणेन पुनर्गमनं निरन्तरं जायमानं वर्तते। तेहरानेन ईरान देशे अवैधरूपेण निवसन्तः अफगानिस्तानदेशस्य नागरिकाः देशत्यागार्थम् आग्रहिताः। अद्यतनवक्तव्ये अफगानिस्तानस्य अन्तरिमप्रधानमन्त्रिकार्यालयेन विगत 4 दशकेषु अफगानिस्तानस्य शरणार्थिनाम् आतिथ्यार्थम् ईरान देशाय कृतज्ञता समर्पिता। एवमेव शरणार्थीनाम् अधिकारस्य निरन्तरं सम्मानं कर्तुम् आह्वानमपि कृतम्। अवधेयं वर्तते यत् विगतमासे अर्धलक्षाधिकाः अफगानिस्तानशरणार्थिनः ईरान देशात् स्वदेशं प्रत्यागताः सन्ति। गुजरातस्य स्वास्थ्यमन्त्री ऋषिकेश पटेलः अवदत् यत् सर्वकारेण वडोदरा सेतुघटनायाः उच्चस्तरीय अन्वेषणं कृतं वर्तते। अन्वेषणसमित्याः प्रारम्भिकप्रतिवेदनानुसारं पथिकानाम् आर्टिकुलेशन क्रश इत्यस्य च कारणेन मुजपुरा-गम्भीरा सेतुः पतितः। अद्य श्रीपटेलेन वडोदरामण्डलस्य पादरा-तालुकायाः मुजपुरे गम्भीरनद्याः सेतुघटनास्थलस्य भ्रमणकाले एतदुक्तम्। समितिः 30 दिवसाभ्यन्तरे विस्तृतं प्रतिवेदनं प्रस्तौति इत्यपि सः उल्लेखितवान्। भारतस्य ऋतुविज्ञानविभागेन अद्य पूर्वीयराजस्थानस्य उत्तरप्रदेशस्य मध्यप्रदेशस्य च पृथक् पृथक् स्थानेषु प्रचण्डवृष्टेः पूर्वानुमानं प्रकटितम्। विभागस्य अनुसारम् अद्य अरुणाचलप्रदेशे, छत्तीसगढे, हरियाणायां, चण्डीगढे, हिमाचलप्रदेशे, झारखण्डे, पञ्जाबराज्ये, उत्तराखण्डे, विदर्भे च प्रचण्डवृष्टिः भवितुं शक्नोति। ऋतुविभागेन आगामिषु 7 दिवसेषु देशस्य पूर्वोत्तर, पश्चिम, पूर्व, मध्यभागेषु च लघुतः मध्यमपर्यन्तं वर्षायाः स्थितेः पूर्वानुमानं प्रकटितमस्ति। टेस्ट क्रिकेट क्रीडायाम् एंडरसन तेंडुलकर ट्रॉफीति क्रीडास्पर्धायाः तृतीया टेस्ट क्रीडा भारत-इंग्लैण्डयोः मध्ये लण्डनस्य लॉर्ड्स क्रीडाङ्गणे प्रचलति। अन्तिमसूचनापर्यन्तं इंग्लैण्ड दलेन द्वितीयदिवसस्य भोजनावकाशं यावत् 7 क्रीडकानां हानौ 53 अधिक 300 धावनाङ्काः समार्जिताः इति वार्ताः।